इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्याः वार्ताः। अद्य संसदः शीतकालसत्रम् आरभते। विभिन्नानां विषयान् अधिकृत्य विपक्षस्य कोलाहलेन संसदः उभयसदने दिवसपर्यन्ताय स्थगिते। लोकसभायां विपक्षस्य मध्य कोलाहले मणिपुरस्य 25,200 वस्तुसेवाकरस्य द्वितीय संशोधन विधेयकं स्वीकृतम्। केन्द्रसर्वकारः लोकप्रशासनस्य उत्कृष्टतायाः कृते प्रधानमन्त्री पुरस्कारार्थं योजनायाः अनुमोदनम् अकरोत्। अपि च सुल्तान अल्जान शाह कप स्पर्धायाः अन्तिमक्रीडायां बेल्जियम देशं विरुध्य 1-0 इति अंकेन विजित्य भारतं रजतपदकं प्राप्नोत्। अथ वार्ताः विस्तरेण। विभिन्नेषु राज्येषु केन्द्रशासितप्रदेशेषु च निर्वाचक भूमिकायां विशेष गहन संशोधनं SIR इत्यादीनां विषयेषु विपक्षस्य कोलाहलानन्तरं लोकसभायाः कार्यं दिवसपर्यन्ताय स्थगितम्। द्वितीयस्थगनस्य अनन्तरम् अपराह्ने 2 यदा लोकसभायाः आरम्भः अभवत् तदा केन्द्रीय वित्तमन्त्री निर्मला सीतारामनः 25,200 मणिपुर वस्तुसेवाकरं द्वितीयं संशोधनं विधेयकं चर्चायै अङ्गीकाराय च प्रस्तुतवती। तदा विपक्षस्य कोलाहलस्य मध्ये ध्वनिमतेन विधेयकं स्वीकृतम्। कोलाहलपूर्णे वातावरणे वित्तमन्त्री निर्मला सीतारामनः तम्बाकू तथा तत्सम्बद्धेषु उत्पादेषु उत्पादशुल्कं वर्धयितुं केन्द्रीय उत्पादशुल्कं संशोधन विधेयकं 2025 प्रस्थापयत्। विपक्षस्य विरोधस्य मध्ये पीठासीन अधिकारी विरोधप्रदर्शनरतेभ्यः सदस्येभ्यः सभायाः कार्याचरणाय अनुमतेः आग्रहं कृतवान्। अनवरत कोलाहलानन्तरं सभा 2 पर्यन्ताय स्थगिता। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् शीतकालसत्रं न केवलम् अनुष्ठानमस्ति अपितु भारतं विकासं प्रति नेतुं प्रयत्नान् अपि प्रवर्धयतीति। शीतकालीन सत्र ये सिर्फ कोई रिचुअल नहीं है, राष्ट्र को प्रगति की ओर तेज गति से ले जाने के जो प्रयास चल रहे हैं उसमें ऊर्जा भरने का काम ये शीतकालीन सत्र भी करेगा, ऐसा मेरा पूरा विश्वास है। संसदः शीतकालसत्रात् प्राक् प्रसारमाध्यमान् सम्बोधयन् श्रीमोदी अवदत् यत् अद्य भारतस्य आर्थिकवृद्धिः उल्लेखनीयम् औन्नत्यम् अवाप्नोत्। सः अवदत् यत् एषा गतिः भारतं विकसितराष्ट्रं कारयितुं नूतनम् आत्मविश्वासं जनयति। जिस गति से आज भारत की आर्थिक स्थिति नई ऊंचाइयों को प्राप्त कर रही है, विकसित भारत के लक्ष्य की ओर जाने में ये हमें नया विश्वास तो जगाती है, नई ताकत भी देती है। प्रधानमन्त्री नरेन्द्र मोदी सर्वेभ्यः पक्षेभ्यः आग्रहं कृतवान् यत् शीतकालीन सत्रं पराजयान् उत्पन्नायाः कुण्ठायाः युद्धक्षेत्रं न भवेत्, न च विजयात् जातस्य दम्भस्य रङ्गमञ्चोऽपि भवेदिति। प्रधानमन्त्री मोदी उक्तवान् यत् सदस्यैः युवभ्यः युव संसत्सदस्येभ्यश्च अवसराः दातव्याः। अद्य संसदः शीतकालीन सत्रस्य आरम्भः अभवत्। अस्मिन् सत्रे 29 दिवसेषु आहत्य 15 उपवेशनानि भविष्यन्ति। प्रातः 11 यदा लोकसभायाः आरम्भः अभवत् तदा लोकसभायाः अध्यक्षः ओम बिरलावर्यः धर्मेन्द्रस्य, कर्नल निवृत्तः सोनारामचौधरीवर्यस्य, प्रोफेसर विजयकुमार मल्होत्रावर्यस्य, रविनायिकस्य च निधने श्रद्धाञ्जलिं समर्पितवान्। यदा लोकसभायां प्रश्नकालः प्रारब्धः तदा विपक्षस्य सदस्याः मतदातृसूच्यां विशेष गहन संशोधनम् इत्यादीन् विविध विषयान् अवलम्ब्य उद्घोषणं कर्तुम् आरभन्त। लोकसभायाः अध्यक्षः ओम बिरलावर्यः विरोध प्रदर्शने संलिप्तानां सदस्यानां व्यवहारे असन्तुष्टिं प्रकटितवान्। सः अवदत् यत् सभायाः कार्येषु विघ्नं न उचितम्। निवेदनानन्तरमपि विपक्षस्य सदस्याः स्वप्रतिरोधं प्रदर्शितवन्तः। तदनन्तरम् अध्यक्षः मध्याह्ने 12 पर्यन्तं सभां स्थगितवान्।
राज्यसभया सभापत्युः सीपी राधाकृष्णनवर्यस्य स्वागतं विहितम्, येन अद्य प्रथमवारं राज्यसभायाः अध्यक्षता कृता। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् राधाकृष्णनवर्यस्य सामान्यजीवनात् उपराष्ट्रपतिपदं प्रति आगमनस्य देशस्य लोकतन्त्रस्य वास्तविकशक्तिं प्रतिबिम्बयति। समाज के प्रति समर्पित होकर के जितना कुछ अपने युवा काल से लेकर अब तक वो करते रहे हैं, वो हम सभी समाज सेवा के प्रति रुचि रखने वाले लोगों के लिए एक प्रेरणा है। सामान्य परिवार से, सामान्य समाज से, राजनीतिक जहां अलग अलग करवट बदलती रही के बावजूद भी आपका यहाँ तक पहुँचना, हम सबका मार्गदर्शन प्राप्त होना, ये भारत के लोकतंत्र की सबसे बड़ी ताकत है। श्री मोदी अवदत् यत् तस्य मार्गदर्शने सभा चर्चां करिष्यति, अग्रे गन्तुं महत्वपूर्णानि निर्णयानि च स्वीकरिष्यति इति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रसर्वकारेण लोकप्रशासनस्य उत्कृष्टतायाः कृते प्रधानमन्त्री पुरस्कारस्य योजना 2025 अनुमोदितास्ति। कार्मिक लोक परिवाद निवृत्ति वेतन मन्त्रालयः अवदत् यत् एतेषां पुरस्काराणाम् उद्देश्यं सम्पूर्णे देशे नागरिक सेवायाः योगदानस्य परिचयः भवेदिति। तमिलनाडु राज्यस्य शिवगंगा नगरे आकस्मिक दुर्घटनायां मृतानां जनानां विषये प्रधानमन्त्रिणा नरेन्द्रमोदिना शोकः प्रकटितः। सः व्रणिताः शीघ्रं स्वस्थाः भवेयुः इति आशां प्रकटितवान्। प्रधानमन्त्रिणा प्रत्येकं मृतानां निकटवर्तिने प्रधानमन्त्री राष्ट्रिय साहाय्य कोषात् 2 लाख रूप्यकाणाम् अनुग्रह धनराशेः घोषणापि कृता। सर्वकारः अवदत् यत् अद्यावधि प्रधानमन्त्री विश्वकर्मा योजनान्तर्गतं 270 लक्षोत्तर 2 कोटि संख्यकाः शिल्पिनः नामाङ्किताः सन्तीति। कार्यं कुर्वतां 18 पारंपरिक व्यापाराणां शिल्पिभ्यः शिल्पिकाभ्यश्च समग्र समर्थनाय 5 वर्षावधिक कालपर्यन्ताय 23 तमे वर्षे योजनेयम् आरब्धा। सूक्ष्म लघु मध्यम उद्यम राज्यमन्त्री शोभा करन्दलाजे राज्यसभायाम् एकस्य प्रश्नस्य लिखितोत्तरे एतत् सूचितवती। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य श्रीमद्भगवद्गीतायाः आगमनेन सम्बद्धस्य गीताजयन्त्याः अवसरे सम्पूर्ण देशवासिभ्यः शुभाशयाः प्रदत्ताः। सामाजिक माध्यमे लिखिते सन्देशे श्रीमोदी अवदत् यत् कर्तव्यपूर्तिं प्रति अमूल्य सन्देशैः अलङ्कृतः अयं दिव्यग्रन्थः भारतीय कुटुम्बे सामाजिक आध्यात्मिक जीवने च अत्यन्तं विशिष्टं स्थानं धत्ते। सः अवदत् यत् गीतायाः दिव्यपदानि प्रत्येकं जनाय निस्वार्थ कार्यार्थं निरन्तरं प्रेरयन्ति इति। कुरुक्षेत्र में ब्रह्म सरोवर पर आयोजित अंतर्राष्ट्रीय गीता महोत्सव में शामिल होना भी मेरे लिए बहुत विशेष रहा। मैं ये देखकर बहुत प्रभावित हुआ कि कैसे दुनिया भर के लोग दिव्य ग्रंथ गीता से प्रेरित हो रहे हैं। इस महोत्सव में यूरोप और सेंट्रल एशिया सहित विश्व के कई देशों के लोगों की भागीदारी रही। राष्ट्रपति द्रौपदी मुर्मुः प्रधानमन्त्री नरेन्द्र मोदी च अद्य नागालैंड राज्यस्य जनेभ्यः राज्यदिवसस्य शुभाशयाः प्रदत्तवन्तौ। सामाजिकान्तर्जालीये सन्देशे राष्ट्रपतिः अवदत् यत् राज्यं समृद्ध संस्कृत्या अनन्त प्राकृतिक सौन्दर्येण च अनुगृहीतमस्ति। भारतीय ऋतुविभागेन हिमाचल प्रदेशे प्रातःकाले घनीभूतायाः कुज्झटिकायाः स्थितेः पूर्वानुमानं कृतमस्ति। आगामी दिनेषु पंजाब मध्यप्रदेश मराठवाड़ा इत्येतेषु प्रदेशेषु शीतलहर्याः स्थितिः ऋतुविभागेन घोषिता अस्ति। विभागेन आन्ध्रप्रदेशे तमिलनाडु राज्ये पुदुच्चेरी प्रदेशे करैक्कल क्षेत्रे तेलंगाना प्रदेशे च पृथक् पृथक् स्थानेषु प्रचण्ड वृष्टेः संभावना प्रकटिता। हॉकी क्रीडायां मलेशिया देशस्य इपोह नगरे सुल्तान अल्जान शाह कप 25+200 इत्यस्मिन् क्रीडायां बेल्जियम देशं 1-0 पराजित्य भारतं रजतपदकं प्राप्नोत् इति वार्ताः।